हाँ जी भैया, हर हर महादेव। हर हर महादेव। एक हमारे गणेश जी का श्री गणेश पंचरत्न स्तोत्र है, कृपया करके आप इसे सुनाइएगा। जी जरूर। मुदाकरात् मोदकं सदा विमुक्ति साधकं कलाधरावतंसकं विलाशिलोकरञ्जकम् अनायकैकनायकं विनाशिते भदेत्यकम् नताशुभाशुनाशकं नमामि तं विनायकम् न ते तरातिभीकरं नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं नताधिकापधुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवैक्त्रिमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चिनार्तिमार्जनं चिरन्तिनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयाधिभूषणम् कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तमन्तकान्तकात्मजम् मचिन्त्यरूपमन्तराय मन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनाम् तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण यो वहम् प्रगायति प्रभातके हृदि स्मरं गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरुष्टभूतिमभ्युपैति सोचिरात्। हर हर महादेव।